सततवत्मालया पदवत्परेण सञ्जितवक्षस्थलपटवासः श्रीभूमिनीला अलर्मेल् मङ्गा समेत श्री श्रीनिवासः सुप्रीतः सुप्रसन्नो विजयता षडैलाधिप एव दैवदन्नः प्रजहात्रीश्वर एव दैवदन्नः पणिशैलाधिप एव दैवदन्नः भगवान् वेङ्कट एव दैवदन्नः श्री श्रीनिवासः परदैवदन्नः श्री श्रीनिवासः परमन्धनन्नः श्री श्रीनिवासः कुलदैवदन्नः श्रीधर्मः भद्राद्ये भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदय सरसिजे भूतकारुण्यलक्ष्मीः भक्त्याग्रे शौर्यलक्ष्मीः निखिलगुणविलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः वयदु विजयताम् सर्वलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमावीधात् शोभामानम् महीयते धान्यम् धनेन्द्रायुः कान्ताय कल्याणनिधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीप्रसन्न वेङ्कटेश्वरभिरस्तु।